श्रीचन्द्रस्तोत्र श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वर निवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वर निवारणम् इदं निशाकरस्तोत्रं
यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः। प्राणं शपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा। सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः। एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं। यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं। दोर्भ्यां वृताभयगदं वरदं सुधांशुं। श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च। प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः। चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं। श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं। श्वेतछत्रधरं देवं सर्वाभरणभूषणम्। एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं। शयापस्मारकुष्ठादि तापज्वरनिवारणम्। इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः। प्राणं शपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः।
ऊरु तारापतिः पातु मृगांको जानुनी सदा अब्धिजः पातु मे जंघे पातु पादौ विधो सदा सर्वाण्यन्यानि चांगानि पातु चंदोखिलं वपुः एतद्धि कवचम दिव्यम भुक्ति मुक्ति प्रदायकम यह पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णां श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयोरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जयवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगांको जानुनी सदा अब्धिजः पातु मे जंघे पातु पादौ विधो सदा सर्वाण्यन्यानि चांगानि पातु चंदोखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णां श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं
चंद्रम च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चंद्रकवच स्तोत्र मंत्रस्य गौतम ऋषिः अनुष्टुप छंदः श्री चंद्रो देवता चंद्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वंदे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शंकरस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चंद्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कंठं च मे सोमं स्कंधे जयवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चंद्रो नाभिं शंकरभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगांको जानुनी सदा अब्धिजः पातु मे जंघे पातु पादौ विधु सदा सर्वाण्यन्यानि चांगानि पातु चंदोखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शंकरस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चंद्रकवच स्तोत्र मंत्रस्य गौतम ऋषिः अनुष्टुप छंदः श्री चंद्रो देवता चंद्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वंदे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शंकरस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चंद्रमः पातु
श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुद बान्धवः पातु कंठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णां श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वास चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयोरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुद बान्धवः पातु कंठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णां श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्
आग्नेय भागे सरथो दशाश्वस चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयोरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता
चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णं श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं
यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरान्वितवपुर्वरशुभ्रवर्णां श्वेताश्वयुक्तरथगां सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम्। आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ चन्द्रकवचं विनियोगः। ओम अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमं स्कन्धे जयवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरु तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधौ सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्।